लक्ष्मी ही लक्ष्म्यो लक्ष्म्यः लक्ष्मीं लक्ष्म्यो लक्ष्मीः। रे कुतः लक्ष्मीरिति जल्पसि? तव जन्मनः प्रभृति अहं लक्ष्म्या वञ्चितः। अये तया किम् अपराधम्? पठतु मे पुत्रिका। रे अलमस्याः पठनेन। सम्माननं कृतवद्भ्यः आचार्येभ्यः धन्यवादाः। इदानीं छात्राणां सन्मार्गदर्शिनी विविधकौशलसम्पादयित्री संस्कृतशिक्षिका श्रीमती यमुनावर्या इतरान् अध्यापकान् अतिशय्य उत्तमाध्यापिकात्वेन चितेति वयं सहर्षं पुनरेकवारं ताम् अभिनन्दामः। अधुना छात्राः किमपि प्रश्नं प्रष्टुं शक्नुवन्ति। श्रीमती यमुनावर्या प्रश्नानाम् उत्तरं ददाति। तदर्थं यमुनावर्यामहं सम्प्रार्थये। सभाई आदावेव क्लिष्टान् प्रश्नान् पृष्ट्वा मां न क्लेशयन्तु इति प्रार्थये। तथापि पृच्छन्तु, यथामति अहं प्रश्नान् समाधातुं प्रयतिष्ये। आचार्ये, सर्वैरभिनन्दनीयमिदम् उत्तमं स्थानं काचित् स्त्री भूत्वा कथं भवती प्राप्नोत्? अहं तु भवन्तः भवत्यः इव साधारणस्त्री एव। अथापि यदा अहं अष्टमकक्षायाम् आसम्, बुभुक्षितास्मि अम्बा। तथा नास्ति, खादामः। अये अनुजा आगता। कक्ष्या जातम्। मातः, मह्यं कुत्र रोटिका? रे अग्रजयोः इयं रोटिका, भवती अपसरा। तर्हि मह्यं किं? त्वं रोटिकया विना न जीवसि? गच्छ, मातरं पृच्छ। यमुने क्रीडामः? आम् क्रीडामः। कुत्र क्रीडितुम्? बालकैः सह क्रीडनीयमेव वा? गच्छ अन्तः। कर्तरी अपेक्षते। तत्र कुत्रचित् स्यात्, स्वयं अन्विष। मातः, मातः, न दृश्यते, कर्तरी कुत्र? किं रे, कीदृशीयं बालिका? किम् अधुना कर्तर्या? केशान् कर्तयितुम्? किम्? सत्यमम्बा, केशान् कर्तयितुम्? किं वदसि मूर्खे? मातः, पश्य, इदं ज्येष्ठस्य युतकम्,
यदि अहं बालकानिव केशान् कर्तयामि तर्हि अहमपि बालकः भवामि, तदनन्तरं तु पिता मया सहापि क्रीडिष्यति खलु। तदर्थमेव मया कर्तरि अन्विष्टा। वद माता, कर्तरि कुत्र वर्तते? किं बालिका आसीति खिद्यसे किं? मास्तु रे, अयं लोकस्य कश्चन दुःस्वभावः। एते तु महिलाः तिरस्कर्तुमेव जानन्ति, किन्तु एकं क्षणं स्त्रीणाम् आनुकूल्येन विना जीवितुमर्हन्ति किम्? किं जीवितेन? स्त्रीभिः विना अस्मिन् लोके जन्म प्राप्नुवन्ति वा? तथापि स्त्रीणाम् उपरि एव अत्याचारः। तथापि पिता किमर्थं सर्वदा मयि कुपितः अस्ति? यमुने, एकं पृच्छामि वा? भूमौ सर्वासां नदीनां नामानि कथं सन्ति? गङ्गा, सरस्वती, यमुना, अये सर्वाणि नामानि स्त्रीणामेव। पुत्री, लोके जनाः स्वपापानि वारयितुं पुण्यनदीमेव गच्छन्ति, तत्रैव स्नान्ति। सर्वाः स्त्रियः एव, तथैव भवती अपि पितुः पापानि वारयन्ती अस्ति। तन्मा सन्तम्। सत्यं, स्त्रियः पुण्यनद्यः इव पापं निवारयन्ति। अद्यापि मातुः तानि वाक्यानि मम हृदये वर्तन्ते। तैः वाक्यैः प्रेरितायाः ममापि किञ्चित् साधनीयम् इति इच्छा समागता। किन्तु मम पिता... यमुने, कुत्र गच्छसि? विद्यालयं गच्छामि। अद्य प्रभृति त्वं विद्यालयं न गमिष्यसि। किं जातं पिता? किमर्थं न गन्तव्यम्? रे, वितण्डवादं मा कुरु, अन्तः गच्छ। अम्बा, पश्यतु, किं जातम्? रे, अलम् अस्याः पठनेन मया अस्याः विवाहः निश्चितः। ते अद्य द्रष्टुम् आगच्छन्ति। अये, किं कथयति? इयं तु लघ्वी बालिका अस्ति। रे, अहं जानामि किं करणीयमिति। न, एवं भवितुं नार्हति। हा, एवं वा? तथा हि अद्य प्रभृति अस्याः विषयेषु अहं न प्रविशामि। माता पुत्री च यथोचितं कुर्वन्तु। ज्येष्ठौ शिक्षयित्वापि एवं पित्रा मम अध्ययनं स्थगितम्। तर्हि कथं पुनः? पित्रा खलु अध्ययनं स्थगितं, किन्तु मम माता जानाति स्म कथम् एका बालिका रक्षणीया इति। माता मां रक्षितवती, मां गृहात् बहिः प्रेषयित्वा विद्यालयेषु पाठितवती। तेन अद्य अहम् अस्मिन् स्थाने अस्मि। अनेकासामपि स्त्रीणाम् एतादृशाः अनुभवाः भवन्त्येव। तदर्थमेव मया उक्तम् अहमपि काचित् सामान्या स्त्री एव इति। सामान्या अपि स्त्री स्वप्नं द्रष्टुं शक्नोति, तस्य साक्षात्करणाय प्रयत्नमपि शक्नोति। अत्र विद्यमानान् सर्वान् प्रति मम इदं निवेदनं वर्तते यत् अत्र या कापि माम् आदर्शरूपेण मा स्वीकुर्वन्तु, किन्तु मम मातरं स्वीकुर्वन्तु। सा पुत्रीं रक्षितवती, पुत्रीं पाठितवती। भवन्तः अपि पुत्रीं रक्षन्तु, पुत्रीः पाठयन्तु। धन्यवादः। तर्हि भवत्याः माता कुत्र? विधिना माता इदानीम् अस्माभिः सह नास्ति, किन्तु पिता अत्र सभायाम् आगतः वर्तते। स्वजीवनेन व्यस्तौ ज्येष्ठौ पितरं न पालयतः, किन्त्वहं तान् त्यक्तुं न शक्ष्यामि। इदानीं दीपप्रदानेन सभाम् अनुगृह्णन्ति श्रीमती यमुनावर्याः।